शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरेत्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशे तानि नामानि त्रिशं यः पते न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् धनार्थी लभते मोक्षम् अभित् गणपति सत्रं सदर्भमास बलम् अभित् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणयस्य एकैकवा सम्पहे तस्य विद्या प्रवृत्सर्वा गणेशस्य प्रसादतः। Bye.